अस्तु योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तरप्तमपोघः एतावता पञ्चमे आन्मिके एतदिदानीं दशमं सूत्रम्। किं करोति तरप्तमपोः कथं करोति। अतिशायने तमभिष्ठनौ द्विवचन विभज्योपपदे तरबीयसुनो इत्यादि सूत्रैः यः तरपु वा तमप् वा विधीयते तस्य घसंज्ञा अनेन सूत्रेण विधीयते। अतः अत्र कैयटः लिखति अतिशायनिकर प्रकरणे एव तादीघः पितौघः वा वक्तव्ये प्रकरणोत्कर्षेण संज्ञाकरणं स्वार्थेऽपि तरवस्ति इति सूचनार्थम् इति किञ्चित् लिखन्नस्ति। किं वक्तुम् इच्छति? तरप्तमप्येतौ प्रत्ययौ कस्मिन्नर्थे विधीयेते? अतिशयार्थे विधीयेते। द्वयोः विभज्य विभक्तव्ये अतिशयने च एतौ प्रत्ययो विधीयेते। तर्हि यत्र तमप्तमपो विधीयेते तत्र एवं सूत्रं कृत्वा तादीघः पितौघः इति वा तरप् तमप् इति प्रत्ययद्वयं तरप् अयमपि पित् तमप् अयमपि पित् अतः पितौघः इति उच्यते चेत् तरप्तमपोः घसंज्ञा भवति इत्यर्थः लभ्यते स्म लघुन्यासेन एव। अथवा तरप् तमप् इति प्रत्ययद्वयमपि तकारादिर्वर्तते तर्हि तत्रैव गत्वा तादीघः इति सूत्रं करोति चेदपि लघुन्यासेन घसंज्ञा कर्तुं शक्यते स्म। तत् त्यक्त्वा यदयं सूत्रकारः तरप्तमपोघः इति किञ्चित् विशिष्टं सूत्रं करोति सः किं ज्ञापयति इत्युक्ते अर्थात् एतेन सह विशिष्टसूत्रकरणेन सह स्थानान्तरे करोति। तरप्तमपोघः इति त्यक्त्वा तादीघः पितौघः इति सूत्रं कुत्र कर्तुं शक्यते स्म? यत्र तरप्तमपोर्विधानमस्ति तत्र कर्तुं शक्यते स्म सुलभतया तद्धितप्रकरणे। परंतु इदानीं किं कुर्वन् अस्ति? संज्ञाप्रकरणे अर्थात् प्रथमपादे कुर्वन् अस्ति। चतुर्थपादं त्यक्त्वा चतुर्थाध्यायं त्यक्त्वा प्रथमाध्यायस्य प्रथमपादे कुर्वन् अस्ति। तेन अयमंशः अवगतो भवति कः स्वार्थे कश्चित् तरप् विधातुं शक्यः इति। स्वार्थे इत्युक्ते प्रकृतेर्यः अर्थः तमेव अर्थं वक्तुमपि कदाचित् तरप्रत्ययः कर्तुं शक्यते यथा अल्पाच्तरम् इत्यत्र प्रयुज्यते इति। अस्तु भाष्यकारः किमभिप्रेति? भाष्यकारः किमारम्भं करोति इति सूत्रस्य स्वीकारे क्लेशं मनसि संस्थाप्य विचारारम्भं करोति। यदि सूत्रम् अङ्गीक्रियते तरप्तमपोघः इति तर्हि कुत्रचित् क्लेशो भवति इति तस्य आरम्भं करोति आक्षिपवार्तिकानुरोधेन। किं तत्? नदी घसंज्ञायां नदीतरे प्रतिषेधः। तरप्तमपोघः इति सूत्रं करोति यत्र तर इति श्रूयते यत्र तम इति श्रूयते तस्य घसंज्ञा भवति इत्यर्थः। यदि भवता एवं घसंज्ञा विधीयते तर्हि नद्यास्तरः नदीतरः इत्यत्र नद्याः तरः नदीतरः प्लवनतरणयोः इति धातोः रुदोरपु इत्यनेन अपु प्रत्यये तर इति रूपम्। अयं प्रत्ययो नास्ति, अयं तर इति शब्दः कृदन्तं किञ्चित् प्रातिपदिकं नद्यास्तरः नदीतरः इत्यस्मिन् अर्थे नदीतरे प्रतिषेधो वक्तव्यः। नदीतर इत्यत्रापि घरूपकल्प इत्यनेन ह्रस्वः प्राप्नोति। कथं प्राप्नोति? नदी इत्यस्य अग्रे तर इति वर्तते। तर इत्यस्य का संज्ञा अस्ति? घसंज्ञा अस्ति तरप्तमपोघः इत्यनेन। अत्रापि तर इति अस्ति, तत्र प्रत्ययोपि तर इति वर्तते। तर इति यत्र वर्तते तत्र घसंज्ञा इति यदि स्वीकुर्मः तर्हि अत्रापि नदीतर इत्यत्रापि तर इति श्रूयते, तस्य घसंज्ञा प्राप्नोति। घसंज्ञा प्राप्नोति चेत् घरूपकल्प इत्यादिना पूर्वं ह्रस्वे नदीतर इति स्यात्। ब्राह्मणीतरा इत्यत्र यथा तरप् प्रत्यये ब्राह्मणी इति दीर्घः न भवति किन्तु ब्राह्मणि इति ह्रस्वः जायते, तद्वदत्रापि नद्यास्तरः नदीतरः तरप्रत्ययो नास्ति, तर इति अयं शब्दः। तस्मिन् परतः अपि
ह्रस्वः स्यात्। अतः किं कर्तव्यं? तरप्तमपोर्घसंज्ञा यदि विधीयते तर्हि घसंज्ञायां नद्यास्तरे प्रतिषेधो वक्तव्यः। अस्य तरशब्दस्य घसंज्ञा न भवति इति किञ्चित् भवता वक्तव्यम् इति। तदानीं वदति, समाधानवार्तिकं वदति। इदम् आक्षेपवार्तिकं घसंज्ञायां नदीतरे प्रतिषेधो वक्तव्यः इति। इदानीं समाधानं वदति किं? घसंज्ञायां नदीतरे अप्रतिषेधः इति। पूर्वमपि अप्रतिषेधः इति वार्तिककारेण पदं प्रयुक्तमासीत्। अप्रतिषेधः इत्यस्य कः अर्थः? अनर्थकः प्रतिषेधः अप्रतिषेधः, प्रयोजनरहितः प्रतिषेधः इत्यर्थः। तर्हि घसंज्ञायां कर्तव्यायां नद्यास्तरः नदीतरः इत्यत्र तरशब्दे घसंज्ञा न भवति इति प्रतिषेधः यः वक्तव्यः इत्युक्तं तस्य किमपि प्रयोजनं नास्ति, अतः सः वक्तव्यः अपि नास्ति। कथं वदति? घसंज्ञायां नदीतरे अप्रतिषेधः, अनर्थकः प्रतिषेधः अप्रतिषेधः। अनर्थकः प्रतिषेधः इत्युक्ते प्रयोजनं तस्य न वर्तते। न प्रतिषेधः इति प्रतिषेधक्रिया नया निषिध्यते इति कैयटः वदति। अतः नद्यास्तरः नदीतरः इत्यत्र घसंज्ञाप्रतिषेधः न वक्तव्यः। यदि घसंज्ञाप्रतिषेधः न उच्यते तर्हि कथं घसंज्ञा न प्राप्नोति? प्राप्यते खलु घसंज्ञा इति पृष्टे घसंज्ञा कस्मान्न भवति इति पृष्टे तदा वदति तरप्ग्रहणं हि औपदेशिकम् इति उत्तरं ददाति। औपदेशिकमित्युक्ते उपदेशावस्थायां यः तर इति वर्तते तस्य ग्रहणम्। उपदेशः इत्युक्ते धातुसूत्रगणोणादि वाच्यलिङ्गानुशासनम् आगमप्रत्ययादेशाः उपदेशाः प्रकीर्तिताः इति उपदेशे जनुनासिक इति सूत्रे बालमनोरमायाम् एषः श्लोकः उद्धृतः अस्ति। तत्र उपदेशः यः अस्ति सः तर इति वर्तते चेत् तर्हि घसंज्ञा भवति। भवतः तु उपदेशः कीदृशः? नदीतरः इत्यत्र तृ इति उपदेशः, अ इति उपदेशः। तृ इत्यत्र ऋकारस्य गुणः भूत्वा उरण्ड्रपरः इति अर्रादेशः भूत्वा तर इति रूपं निष्पद्यमानम्। इदम् उपदेशिकं नास्ति, आतिदेशिकमस्ति। उपदेशानन्तरं क्रियायां क्रियमाणायां सन्धिक्रियायां क्रियमाणायां ततः परं जायमानं रूपमस्ति तर इति। तस्मात् नेदं कीदृशम् औपदेशिकम्। अतः औपदेशिकस्य तरपः घसंज्ञा भवति इति वदामः। अयम् औपदेशिको नास्ति, तस्मादत्र घसंज्ञा न भविष्यति उत्तरं वदति। अतः प्रतिषेधः न वक्तव्यः। नदीतरः इत्यत्र दोषवारणार्थं प्रतिषेधः नापेक्षितः। कथं नापेक्षितः? तरप्ग्रहणं हि औपदेशिकम् इत्युक्तम्। औपदेशिकस्य तरपोर्ग्रहणं न चैष उपदेशे तरप् शब्दः। अत्र तरविति न वर्तते, तृ इति धातुर्वर्तते, अप् इति प्रत्ययश्च वर्तते, तरविति नास्ति इति। तरग्रहणं हि औपदेशिकम् इत्युक्तं खलु। तर्हि एतत् कर्तव्यं भवता सूत्रे तरप्तमपोघः औपदेशिकौ इति। तरप्तमपौ औपदेशिकौ घः इति खलु वक्तव्यं सूत्रं। तर्हि यदि औपदेशिकयोः तरप्तमपोः ग्रहणमपेक्षते भवता तर्हि सूत्रे औपदेशिकमिति पदं योज्यम् अन्येषां व्यावृत्त्यर्थम् इति प्रश्ने वक्तव्यमेतत् नहि नास्ति भो, एतत् न वक्तव्यम्। औपदेशिक इति पदमपि न प्रयोक्तव्यं। कुतः? कथमनुच्यमानं गम्स्यते? यदि न उच्यते तर्हि कथमवगम्यते भोः इति पृष्टे सम्यक् तत्र उत्तरं कथयति। एतत् किञ्चित् प्रधानमुत्तरं। बहुषु विषयेषु एतस्य उत्तरस्य अपेक्षा भवति। किञ्चित् स्मरणे कुर्वन्तु। इह हि व्याकरणे सर्वेष्वेव सानुबन्धकग्रहणेषु रूपमाश्रियते यत्नास्य एतद् रूपमिति। रूपनिग्रहश्च शब्दस्य नान्तरेण लौकिकं प्रयोगम्। तस्मिंश्च लौकिके प्रयोगे सानुबन्धकानां प्रयोगो नास्तीति कृत्वा द्वितीयः प्रयोगः उपास्यते। कोऽसौ उपदेशो नाम न च एष उपदेशे तरः शब्दः इति।
किम् उत्तरं वदन्नस्ति उपदेशग्रहणं न क्रियते चेदपि स एव अर्थः व्याकरणशास्त्रे सिद्धो भवति। कथं सिद्धः भवति इति प्रश्ने सर्वेष्वेव सानुबन्धकग्रहणेषु रूपमाश्रियते यत्र अस्य एतद्रूपमिति। तर्हि तरपु तमपु इति यत्र श्रूयते व्याकरणम् अथवा किं भाषा इत्यस्य किं स्थानं प्रयोगः एव स्थानं। प्रयोगः नास्ति चेत् सा काचित् भाषा न तिष्ठति। तर्हि व्यवहाराभावे अस्य प्रयोजनं नास्ति, व्यवहारं दृष्ट्वा एव गन्तव्यं। तर्हि सानुबन्धकग्रहणेषु रूपमाश्रियते। तर्हि यत्र तरपु तमपु इति श्रूयते तत्र घसंज्ञा इति वदामः। परन्तु तरपु तमपु इति कुत्रचित् श्रूयते वा? नैव श्रूयते। यतोहि सः पकारः हलन्त्यमिति सूत्रेण इत्संज्ञकः तस्य लोपः इत्यनेन तस्य लोपो भविष्यति। किं श्रूयते? तर इत्येव श्रूयते, तम इत्येव श्रूयते, तरपु तमपु इति न श्रूयते। अतः वदन्नस्ति इह हि व्याकरणे सर्वेष्वेव सानुबन्धकग्रहणेषु रूपमाश्रियते। रूपं नाम अनुपूर्वी, स्वरूपमाश्रियते यत्रास्य एतद्रूपमिति। रूपनिग्रहश्च, निग्रहः इत्युक्ते ज्ञानं। तर्हि रूप अवगमः, रूपावगमश्च ग्रहणञ्च कुत्र भवति? शब्दस्य नान्तरेण लौकिके प्रयोगं। शब्दस्य रूपनिग्रहः लौकिकप्रयोगं विना नावगम्यते। लोके व्यवहारं विना शब्दस्य स्वरूपं नावगम्यते। तस्मिंश्च लौकिके प्रयोगे सानुबन्धकानां प्रयोगो नास्ति। अनुबन्धसहितः प्रयुज्यते वा? रामेण इति रूपसिद्धिः कर्तव्या अस्ति। कः प्रत्ययः? टा इति प्रत्ययः। तत्र टकारस्य इत्संज्ञालोपाभ्याम् अपहारे रामेण इति किञ्चित् रूपं प्रयुञ्ज्महे वयं। रामटा इति प्रयोगं कुर्मो वा? न कुर्मः। तर्हि इत्संज्ञकस्य प्रयोगः न क्रियते लोके। तस्मिंश्च लौकिके प्रयोगे सानुबन्धकानां प्रयोगो नास्ति। तर्हि कुत्र अवगन्तव्यम्? अयं सानुबन्धको वा न वा इति प्रश्ने द्वितीये प्रयोगे स्वीकर्तव्यं। द्वितीयः प्रयोगः उपास्यते। कः अयं द्वितीयः प्रयोगो नाम? उपदेशः। तर्हि उपदेशः तस्य द्वितीयः प्रयोगः। न चैष उपदेशे तरप् शब्दः। अतः नदीतर इत्यत्र यः तर वर्तते सः तरप् नास्ति उपदेशे इति एवं रूपेण अवगन्तुं शक्यते। तस्मात् सूत्रे पुनः उपदेशग्रहणं न कर्तव्यम् इति एकम् उत्तरं दत्तम्। द्वितीयं पुनरुत्तरं वदति एतावत्पर्यन्तं नदीसंज्ञायां किं क्षन्तव्या घसंज्ञायां नदीतरे प्रतिषेधः वक्तव्यः इति विचिन्त्य न वक्तव्यः तथैव उत्तरं सिद्ध्यति, समाधानं सिद्ध्यति इति चर्चा क्रियमाणा आसीत्। इदानीं तु किञ्चित् तुष्यतु दुर्जनन्यायवत् अन्यथैव व्याख्यानं करोति भाष्यकारः। अस्तु भवतु घसंज्ञा, किं प्रयोजनमस्ति इति पृच्छति। भवतु नद्यास्तरः नदीतरः इत्यत्र तरशब्दस्य घसंज्ञा भवति। कः क्लेशः? कोऽपि क्लेशो नास्ति इति वदन्नस्ति। अथवा अस्तस्य घसंज्ञा नद्यास्तरः नदीतरः इत्यत्र तरशब्दस्य घसंज्ञा भवतु, को दोषः? घादिषु नद्याः ह्रस्वो भवति इति ह्रस्वत्वं प्रसज्येत। भोः, यदि घसंज्ञा भवति तर्हि घरूपकल्पचेलद्रुमगोत्रमतः तेषु न्योनेकाचो ह्रस्वः इति सूत्रेण नदी तर इत्यवस्थायाम् ईकारस्य ह्रस्वः प्राप्नोति, नदीतर इति प्राप्नोति, प्रसज्येत, ह्रस्वः प्रसज्येत इति पृष्टम्। समानाधिकरणेषु घादिष्वित्येवं तत्। भोः, तत्र तथा नास्ति। नद्यास्तरः नदीतरः इति न, अतिशायनिकश्च स्वार्थिकत्वात् समानाधिकरणः इति वदन्नस्ति। समानाधिकरणं नाम एकस्मिन् अर्थे प्रयुज्यमानत्वं। तत्र समानविभक्त्यन्तत्वम् एकविषयकत्वं वा समानाधिकरण्यम् इति वक्तव्यं। यथा सुन्दरः रामः इति वक्तव्यं। सुन्दरः रामः इति उभयोः शब्दयोः समानाधिकरण्यं। समानाधिकरण्यं नाम एकद्रव्यवृत्तित्वम् अस्ति। यः एव रामः सः एव सुन्दरः। तर्हि सुन्दरशब्देनापि रामः एव उच्यते, रामशब्देनापि तदेव पिण्डम् उच्यते। अतः सुन्दरः रामः इत्यनयोर्मध्ये समानाधिकरण्यमस्ति। परन्तु नद्यास्तरः नदीतरः इत्यत्र नद्याः इति षष्ठी, तरः इति प्रथमा। तर्हि विभिन्नविभक्त्यन्तता वर्तते।
तस्मादत्र सामानाधिकरण्यं नास्ति। सामानाधिकरण्यं यत्र भवति तत्र एव ह्रस्वः भवति, अन्यत्र ह्रस्वः न भवति। भोः प्रत्ययः यदा प्रयुज्यते, तरप् प्रत्ययः भवति चेत् ब्राह्मणी तरा इति करणसन्दर्भे तरप् प्रत्ययः भवति चेत् समानाधिकरण्यमस्ति वा इति प्रश्ने तरप् प्रत्ययः स्वार्थे विभज्योपपदे स्वार्थे विधीयते, अतः तस्य सामानाधिकरण्यं भवितुमर्हति। अतः यत्र सामानाधिकरण्यं तत्रैव ह्रस्वः, यत्र सामानाधिकरण्यं नास्ति तत्र ह्रस्वोऽपि नास्ति। तस्मात् नद्यास्तरः नदीतरः इत्यत्र तरशब्दस्य गसंज्ञा भवति चेदपि ह्रस्वस्तु न भवति। तस्मात् दोषाभावात् गसंज्ञां करोतु भवान्, अस्माकं कापि क्षतिर्नास्ति इति वदति भाष्यकृत्। समानाधिकरणेषु घादिष्वित्येवं तत् यदा तर्हि सैव नदी स एव तरः तदा प्राप्नोति। एवं कुर्मः, भवता एतावत्पर्यन्तं षष्ठीसमासः स्वीकृतः, अहम् अन्यत् किञ्चित् स्वीकरोमि। नद्याः तरः नदीतरः इति न, नदी च असौ तरश्च इति किञ्चिदेवं करोमि। या एव नदी स एव तरः, कर्मधारयवत्। कर्मधारय समासं किञ्चित् स्वीकरोमि, तदानीं भवितुमर्हति खलु। तीर्यते इति तरः, तीर्यते इति तरः इति स्वीकृत्य तदा किं क्रियते, नदी च असौ तरश्च इति किञ्चित् कुर्मः, तदानीं कर्मधारये तु सामानाधिकरण्यम् आगच्छति। सुन्दररामः इतिवत् नदीतरः इत्यत्र सामानाधिकरण्यमस्ति। इदानीं खलु पुंवद्भावः पुनः पुंवद्भावान् ह्रस्वः इदानीं पुनः प्राप्येत खलु इति प्रश्ने तदापुत्तरं वदति स्त्रीलिंगेषु घादिष्वित्येवं तत्। भोः इदानीमपि ह्रस्वः तत्र न प्राप्नोति, सामानाधिकरण्यमस्ति चेदपि ह्रस्वस्तु न प्राप्नोति। कथं न प्राप्नोति, स्त्रीलिंगेषु घादिषु इत्येवं तत्। तत्र स्त्रीलिङ्गघादिर्नास्ति, तर इति पुल्लिङ्गः वर्तते, स्त्रीलिङ्गः घादिर्नास्ति, तस्मात् ह्रस्वो न भवति। अयि भो इदं किं स्त्रीलिङ्गघा इत्युक्ते स्त्रीलिङ्गश्चासौ घश्च इति कथम् इति प्रश्ने तत्र उत्तरं वदन्नस्ति, अवश्यञ्च एतदेवं विज्ञेयं सामानाधिकरणेषु गाधिषु इत्युच्यमाने इह प्रसज्येत महिषीरूपमिव ब्राह्मणीरूपमिवेति। महिष्याः रूपं महिषीरूपं तदिव इत्यस्मिन् अर्थे रूपमिति कश्चन प्रत्ययः अस्ति, रूपप् इति कश्चित् अन्यः प्रत्ययः अस्ति, तस्मिन् परतः अपि ह्रस्वः विधीयते। केवलम् अत्रैव न, घसंज्ञायां केवलं ह्रस्वः न विधीयते। घरूपकल्पचेलद्रुम गोत्रमतः तेषु यथा विधीयते तद्वत् रूपप्रत्ययेपि पुंवद्भावादिकं किञ्चित् कार्यं विधीयते। तत्र इदानीं दोषः प्रसज्येत। महिषी रूपमिव, यत्र रूपशब्दः, रूपमिति प्रत्ययो नास्ति, अथापि रूपमिति पुरतः अस्ति इति कृत्वा महिषी रूपम् इति किमपि स्यात्। ब्राह्मणी रूपमिव ब्राह्मणी रूपम् इति किञ्चित् अन्यदेव रूपं स्यात्। अतः इतरत्र दोषवारणाङ्गत्वेन ह्रस्वविधायके सूत्रे किमिति वक्तव्यं, स्त्रीलिङ्गेषु घादिषु उत्तरपदेषु ह्रस्वो भवति इति वक्तव्यं। तथा स्वीक्रियमाणे नद्यास्तरः नदीतरः इत्यत्रापि दोषः नास्ति। तस्मात् तरप्तमपोघः इति सूत्रे क्रियमाणे कुत्रापि अतिव्याप्तिर्वा अव्याप्तिर्वा न वर्तते इति कृत्वा सूत्रं साधुरेव इति एतावान् विषयः भाष्यकृता चर्चितः। इतोपि सः एकः अंशः योजनीयः, अत्र तरप्तमबन्तस्य संज्ञा भवति वा केवलयोस्तरप्तमपोर्वा इति प्रश्नं कृत्वा संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं न भवति इति यद् मया पूर्वमुक्तं, सः अपि विचारः अनेन सह योजनीयः भवति इति एतावत् अस्य सूत्रस्य विषये भाष्यम्। इत ऊर्ध्वं वर्तते संख्यासंज्ञाविधायकं, तत् अग्रे वक्ष्यामः।